आद्यन्ताक्षरसंलक्ष्यम् अक्षरं व्याप्यत स्थितम्। अग्निज्वालासमं नाद बिन्दुरेन्वितम्। अग्निज्वालासमाक्रान्तं मनोमलविशोधकम् दैदीप्यमानं हृत्पद्मे तत्पदं नौमि निर्मलम्। अर्हमित्यक्षरं ब्रह्मवाचकं परमेष्ठिन सिद्धचक्रस्य सद्बीजं सर्वतः प्रणिदध्महे। ॐ नमो हृद्भ्य ईशेभ्य ॐ सिद्धेभ्यो नमो नमः। ॐ नमः सर्वसूरिभ्य उपाध्यायेभ्य ॐ नमः। ॐ नमः सर्वसाधुभ्य ॐ ज्ञानेभ्यो नमो नमः। ॐ नमस्तत्त्वदृष्टिभ्य चारित्रभ्यस्तु ॐ नमः। श्रेयसेस्तु श्रियस्त्वेत् दर्हदाद्यष्टकं शुभम्। स्थानेष्वष्टसु विन्यस्तं पृथग्बीजसमन्वितम्। आद्यं पदं शिखां रक्षेत् परं रक्षेत्तु मस्तकम्। तृतीयं रक्षेन्नेत्रे द्वे तुर्यं रक्षेच्च नासिकाम्। पञ्चमं तु मुखं रक्षेत् षष्ठं रक्षेच्च घण्टिकाम्। नाभ्यन्तं सप्तमं रक्षेत् रक्षेत् पादान्तमष्टमम्। पूर्वं प्रणवतः सान्तः सरेफोद्वयब्धिपञ्चशान्। सप्तष्टिदश सूर्याङ्कान् श्रितो बिन्दुस्वरान् पृथक्। पूज्यनामाक्षरा आद्यः पञ्चदर्शनबोधने। चारित्रेभ्यो नमो मध्ये ह्रीं सान्तः समलङ्कृतः। जम्बूवृक्षधरो द्वीप क्षारोदधि समावृतः। अर्हदाद्यष्टकैरष्ट काष्ठादिष्ठैरलङ्कृतः। तन्मध्ये सङ्गतो मेरुः कूटलक्षैरलङ्कृतः। उच्चैरुच्चैरस्तरस्तार तारामण्डलमण्डितः। तस्योपरि सकारान्तं बीजमध्यास्य सर्वगं नमामि बिम्बमार्हन्त्यं ललाटस्थं निरञ्जनम्। अक्षयं निर्मलं शान्तं बहुलं जाड्यतोज्झितं। निरीहं निरहङ्कारं सारं सारतरं घनम्। अनुद्धतं शुभं स्फीतं सात्विकं राजसम्मतं। तामसं चिरसम्बुद्धं तेजसं शर्वरीसमम्। साकारं च निराकारं सरसं विरसं परं। परापरं परातीतं परं परपरापरम्। सकलं निष्कलं तुष्टं निर्वृत्तं भ्रान्तिवर्जितं। निरञ्जनं निराकारं निर्लेपं वीतसंशयम्। ईश्वरं ब्रह्म सम्बुद्धं शुद्धं सिद्धं मतं गुरुं। ज्योतिरूपं महादेवं लोकालोकप्रकाशकम्। अर्हदाख्यस्तु वर्णात् सरेफो बिन्दुमण्डित। तुर्यस्वरकलायुक्तो बहुधा नादमालित। एकवर्णं द्विवर्णं च त्रिवर्णं तुर्यवर्णकम्। पञ्चवर्णमहावर्णं सपरं च परापरम्। अस्मिन् बीजे स्थिता सर्वे ऋषभाद्या जिनोत्तमा। वणैर्निजैर्निजैर्युक्ता ध्यातव्यास्तत्र संगता। नादशचन्द्रसमाकारो बिन्दुर्नीलसमप्रभ। कलारुणसमासान्त स्वर्णाभ सर्वतोमुख। शिरसंलीन ईकारो विनीलो वर्णतः स्मृत। वर्णानुसार संलीनं तीर्थकुन्मण्डलं स्तुमः। चन्द्रप्रभपुष्पदन्तौ इति समाश्रितौ। बिन्दुमध्यगतौ नेमि सुव्रतौ जिनसत्तमौ। पद्मप्रभवासुपूज्यौ कलापदं तिष्ठितौ। शिर स्थिति संलीनौ पार्श्वमल्लिजिनोत्तमौ। शेषासतीर्थकृतः सर्वे हरस्थाने नियोजिता। मायाबीजाक्षरं प्राप्ताश्चतुर्विंशतिरर्हताम्। गतरागद्वेषमोहा सर्वपापविवर्जितः। सर्वदा सर्वकालेषु ते भवन्तु जिनोत्तमः। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा। तयाच्छादित सर्वांगं मां हिनस्तु डाकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा। तयाच्छादित सर्वांगं मां हिनस्तु याकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा। तयाच्छादित सर्वांगं मां हिनस्तु राकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा। तयाच्छादित सर्वांगं मां हिनस्तु लाकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तयाच्छादित सर्वांगं मां हिनस्तु काकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तयाच्छादित सर्वांगं मां हिनस्तु शाकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तयाच्छादित सर्वांगं मां हिनस्तु हाकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तयाच्छादित सर्वांगं मां हिंसन्तु पन्नगा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तयाच्छादित सर्वांगं मां हिंसन्तु हस्तिना। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तयाच्छादित सर्वांगं मां हिंसन्तु राक्षसा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तयाच्छादित सर्वांगं मां हिंसन्तु वह्नयः। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तयाच्छादित सर्वांगं मां हिंसन्तु सिंहका। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तयाच्छादित सर्वांगं मां हिंसन्तु दुर्जना। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तयाच्छादित सर्वांगं मां हिंसन्तु भूमिपा। श्रीगौतमस्य या मुद्रा तस्या या भुवि लब्धय ताभिरभ्यधिकं ज्योतिरर्हन् सर्वनिधीश्वरा। पातालवासिनो देवा देवा भूपीठवासिना स्वर्वासिनोऽपि ये देवा सर्वे रक्षन्तु मामिता। ये वधिलब्धयो ये तु परमावधिलब्धय ते सर्वे मुनयो दिव्या मां संरक्षन्तु सर्वदा। ॐ श्री ह्रीश्च धृतिर्लक्ष्मी गौरी चण्डी सरस्वती जाम्बा विजया क्लिन्ना जिता नित्या मदद्रवा। कामांगा कामबाणा च सानन्दानन्दमालिनी। माया मायाविनी रौद्री कला काली कली प्रिया। एताः सर्वा महादेव्यो वर्तन्ते या जगत्त्रये। मह्यं सर्वा प्रयच्छन्तु कान्ति कीर्ति धृतिं मतिम्। दुर्जना भूतवेताला पिशाचा मुद्गलास्तथा ते सर्वेऽप्युपशाम्यन्तु देवदेव प्रभावता। दिव्यो गोप्यः सुदुष्प्राप्य श्रीऋषिमण्डल स्तव भाषितस्तीर्थनाथेन जगत्त्राणकृते अनघ। रणे राजकुले वह्नौ जले दुर्गे गजे हरौ शमशाने विपिने घोरे स्मृतो रक्षति मानवम्। राज्यभ्रष्टा निजं राज्यं पदभ्रष्टा निजं पदम् लक्ष्मीभ्रष्टा निजां लक्ष्मीं प्राप्नुवन्ति न संशय। भार्यार्थी लभते भार्यां सुतार्थी लभते सुतं वित्तार्थी लभते वित्तं नरस्मरणमात्रतः। स्वर्णे रौप्ये पटे कांस्ये लिखित्वा यस्तु पूजयेत् तस्यैवाष्टमहासिद्धिर्गृहे वसति शाश्वती। भूर्जपत्रे लिखितवेदं गलके मूर्घ्नि वा भुजे धारितं सर्वदा दिव्यं सर्वभीतिविनाशकम्। भूतैः प्रेतैर्ग्रहैर्यक्षैः पिशाचैर्मुद्गलैर्मलैः वातपित्तकफोद्रेकैर्मुच्यते नात्र संशय। ॐ भूर्भुवः स्वस्त्रैपीठवर्तिनः शाश्वताजिनः तैः स्तुतैर्वन्दितैर्दष्टैर्यत् फलं तत् फलं श्रुतौ। एतद् गोप्यं महास्तोत्रं न देयं यस्य कस्यचित् मिथ्यात्ववासिने दत्ते बालहत्या पदे पदे। आचामलादितपः कृत्वा पूजयित्वा जिनावलिम् अष्टसाहस्रिको जापः कार्यस्तत्सिद्धिहेतवे। शतमष्टोत्तरं प्रातर्ये पठन्ति दिने दिने तेषां न व्याधयो देहे प्रभवन्ति न चापादः। अष्टमासावधिं यावत् प्रातः प्रातस्तु यः पठेत् स्तोत्रमेतन्महातेजो जिनबिम्बं स पश्यति। दृष्टे सत्यर्हतो बिम्बे भवे सप्तमके ध्रुवम् पदं प्राप्नोति शुद्धात्मा परमानन्दसम्पदाम्। विश्ववन्द्यो भवेद् ध्याता कल्याणानि च सोऽश्नुते। गत्वा स्थानं परं सोऽपि भूयस्तु न निवर्तते। इदं स्तोत्रं महास्तोत्रं स्तुतीनामुत्तमं परम्। पठनात् स्मरणात् जापात् लभते पदं व्ययम्।